श्रीगणेशाय नमः। हरिः ॐ मां ससरशिरेखा पुरुखः सशराक्षः सहस्रपात शभूमिगुं सर्पतस्पृतवात्यतिष्ठदशाङ्गुलं मा पुरुख एवेदगुं सर्पं यदभूतं यक्ष भावयं मा उतामृततवस्ये सानो जदन्नेनातिरोहति एतावानस्य महिमातो ज्यायाश्च पुरुखः पादस्य वृषवा भूतानि त्रिपादस्यामृतं दिवि त्रिपादोर्धव उदयितपुरुखः पादस्येहा भवत पुनः ततो विकमं व्यकरामसशासनां न शने अभि ततोऽपिराड जायत विराज अधिपुरुखः स जात अत्यर्च्यत पश्चात् भूमिमथो पुरः तस्मादग्न्या सर्पहुतः सम्भृतं पृखदाज्यं मा पशुंस्ताश्चकरे पायभया नारण्या ग्रामयाश्च जय तस्मादग्न्या सर्पहुतरिचः सामानि जगनीरे छन्दागुंसि जगनीरे तस्माद्यजस्तस्मादजायत तस्मादशवा अजायन्त जे केचोभयादतः गावः जगनीरे तस्माज्जाता अजावयः तं जज्ञं भरहि किं प्रौक्षन् पुरुखं जातमग्रतः तेन देवा अयजन्त साध्या ऋषयश्च जे यत्पुरुखं यददुः कतिधा व्यकल्पयन् मुखं किमस्यासीत् किं बाहुः किमुरुपादा उच्यते ब्राह्मणस्य मुखमांसीद्बाहुराजन्यः कृतः ऊरु तदस्य यद्वैश्यः पदव्यां गुंशूद्रो अजायत चन्द्रमा मनसो जातचक्षुः सूर्यो अजायत श्रोत्राद्वायुश्च प्राणश्च मुखादग्निरजायत नाभ्या आसीदन्तरिक्षगुं शीर्षो द्यौः समवर्तत पदव्यां भूमिर्दिशः श्रोत्रा तथा लोकान् अकल्पयन् यत्पुरुषेण हविका देवा जिज्ञमतन्वतपसन्तो स्यासीदाच्यं ग्रीखमिदमः शरद्भिः शब्दास्यासनपरिधय स्त्रीः सप्तशमिदः कृताः देवा यदग्न्यन्तन्वाना अवदनं पुरुखं पशुं जगनेन जज्ञमयजन्त देवास्तानि धर्माणि प्रथमान्यासन् तेहनाकं महिमानः सचन्द्रजत्र पूर्वे साध्याः सन्ति देवाः